श्रीमते रामानुजाय नमः। श्री वैकुंठस्थवः श्री वत्स चिन्ह मिश्रेभ्यो नमः उक्तिमधीमहे यदुक्तयस्त्रयी कंठे यान्ति मंगलसूत्रताम् यो नित्यमच्युत पदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। त्रैविद्यवृद्धजनमूर्धविभूषणं यत् सम्पच्च सात्विकजनस्य यदेव नित्यं यद्वा शरण्यमशरण्यजनस्य पुण्यं तत्संश्रयेमवकुलाभरणाङ्घ्रियुग्मं भक्तिप्रभावभवदद्भुतभावबन्ध संदुक्षित प्रणयसाररसौघपूर्णः वेदार्थरत्ननिधिरच्युत दिव्यधाम जीयात्परांकुशपयोधिरसीमभूमा यन्मङ्गलाय महते जगतामुशन्ति त्रैविष्टपान्यपि पदानि यदाश्रयाणि वन्दामहे सरसिजेक्षणमद्वितीयम् वेदान्तवेद्यमनितं प्रथमं महस्तत् पीताम्बरं वरदशीतलदृष्टिपातम् आजानुलं विभुजमायतकर्णपाशं तन्मेघमेचकमुदग्रविशालवक्षः लक्ष्मीधरं किमपि वस्तु ममाविरस्तु यत्तत्त्वमक्षरमदृश्यमगोत्रवर्णम् अग्राह्यमव्ययमनीदृशमद्वितीयम् ईशानमस्य जगतो यदनोरणीयः तद्वैष्णवं पदमुदारमुदाहरामः आम्नायमूर्धनि च मूर्धनि चोर्ध्वपुंसां यद्धाम वैष्णवमभीक्ष्णतरं च कास्ति तन्मादृशामपि च गोचरमेति वाचो मन्ये तदीयमिदमाश्रितवत्सलत्वं जानन्नपीह किल मामनपत्रपिष्णुः विष्णोः पदप्रणयिनीं गिरमाद्रियेऽहं न श्वावलीढमपि तीर्थमतीर्थमाहुः नोदन्यतापि च शुना किल लज्जितव्यं देवस्य दैत्यमथनस्य गुणेष्वियत्ता संख्या च वाङ्मनसगोचरमत्यभूताम् अप्येवमन्वपि च तत्र ममार्तिशान्त्यै कीटस्य दृश्यत उदन्वति विपृशालम् प्रेमार्द्रविह्वलगिरः पुरुषाः पुराणाः त्वां तुष्टुवुर्मधुरिपो मधुरैर्वचोभिः वाचो विडम्बितमिदं मम नीच वाचः क्षान्तिस्तु ते सविषया मम दुर्वचोभिः आज्ञातवात्र भवती विदितात्रयी सा तां हि प्रमाणमुपजग्मुरतीन्द्रियेऽर्थे अभासभूयमभियान्त्यपराणि दोषैः एषा तु दोषरहिता महिता पुराणी अन्तर्हितो निधिरसि त्वमशेषपुंसां लभ्योऽसि पुण्यपुरुषैरितरैर्दुरापः तत्र त्रयीं सुकृतिनः कृतिनोऽधिजग्मुः बाह्येषु बाह्यचरितैरितरैर्निपेते चित्रं विधेर्विलसितं त्विदमाविरस्ति दुष्टात्मनामयमहो किल दुर्विपाकः यत्केचिदत्र भवतीं श्रुतिमाश्रयन्तोऽपि अर्थे कुदृष्टिविनिविष्टधियो विनष्टाः बाह्याः कुदृष्टयैति द्वितयेऽप्यपारम् घोरं तमः समुपयन्ति न हीक्षसे तान् जग्धस्य काननमृगैर्मृगतृष्णिकेप्सोः कासारसत्त्वनिहतस्य च को विशेषः न्यायस्मृतिप्रभृतिभिर्भवतानि सृष्टैः वेदोपब्रह्मणविधा उचितैरुपायैः श्रुत्यर्थमर्थमिव भानुकरैर्विभेदुः त्वद्भक्तिभावितविकल्मषे मुषीकाः ये तु त्वदग्निसरसीरुहभक्तिहीनाः तेषाममीभिरपि नैव यथार्थबोधः
पितज्ञमञ्जनमनापुषि जातु नेत्रे नैव प्रभाभिरपि शङ्कसि तत्त्वबुद्धिः तत्त्वार्थतत्परपरशतवेदवाक्यैः सामर्थ्यतः स्मृतिभिरप्यसतादृशीभिः त्वमेव तत्त्वपरसात्विकसत्पुराणैः दैवज्ञधीभिरपि निश्चिनुमः परेशम् अन्यत्र तु क्वचन केचिदिहेश शब्दात् लोकप्रसिद्धिमुपगम्यतमीशमाहुः तैश्च प्रसिद्धिविभवस्य समूलतायै ग्राह्यात्रयी त्वयि तु साच्युतसम्मुखीनाम् यः कल्वणोऽरुणतरो महतो महीयान् आत्मा जनस्य जनको जगतश्च योऽभूत् वेदात्मकप्रणवकारणवर्णवाच्यम् तं त्वां वयं तु परमेश्वरमामनामः आत्मेश्वरोऽसि न परोऽस्ति तवेश्वरोऽन्यः विश्वस्य चाधिपतिरस्य परायणं च नारायणाच्युतपरस्त्वमिहैक एव ब्रह्मादयोऽपि भवदीक्षणलब्धसत्ताः नित्यः समाभ्यधिकवर्जित ऊर्जित श्रीः नित्येक्षरे दिवि वसन् पुरुषः पुराणः सत्त्वप्रवर्तनकरो जगतोऽस्य मूलम् नान्यस्त्वदस्ति धरणीधरवेदवेद्यः यं भूतभव्यभवदीशमनीशमाहुः अन्तःसमुद्रनिलयं यमनन्तरूपम् यस्य त्रिलोकजननी महिषी च लक्ष्मीः साक्षात् स एव पुरुषोऽसि सहस्रमूर्धा सर्वश्रुतिष्वनुगतं स्थिरमप्रकम्प्यम् नारायणाह्वयधरं त्वमिवानवद्यम् सूक्तं तु पौरुषमशेष जगत्पवित्रम् त्वामुत्तमं पुरुषमीशमुदा जहार आनन्दमैश्वरमवाङ्मनसावगाह्यम् आम्नासिषु शतगुणोत्तरितक्रमेण सोऽयं तवैव नृषु हि त्वमिहान्तरात्मा त्वं पुण्डरीकनयनः पुरुषश्च पौष्णः यन्मूलकारणमबुध्यत सृष्टिवाक्यैः ब्रह्मेति वा सदिति वात्महिराथ वा तत् नारायणस्तुतिमहोपनिषद्ब्रवीति सौबालिकी प्रभृतयोऽप्यनुजग्मुरेणाम् ज्योतिः परं परमतत्त्वमथो परात्मा ब्रह्मेति च श्रुतिषु यत्परवस्त्वधीतम् नारायणस्तदिति तद्विशिनष्टि काचित् विष्णोः पदं परममित्यपरा गृणाति सन्तीदृशः श्रुतिशिरस्सु परसहस्राः वाचस्तव प्रथयितुं परमेशि तृत्वम् किञ्चेह नव्यजगणः कृमिधातृभेदम् क्रमं जगन्ति निगिरन् पुनरुद्गिरंश्च रूपश्रिया परमया परमेण धाम्ना चित्रैश्च कैश्चिदुचितैर्भवतश्चरित्रैः चिह्नैरणिह्नवपरैरपरैश्च कैश्चित् निश्चिन्वते त्वयि विपश्चितैषि तृत्वम् यस्याः कटाक्षणमनुक्षणमीश्वराणाम् ऐश्वर्यहेतुरिति सर्वजनीनमेतत् तां श्रीरिति त्वदुपसंश्रयणान्निराहुः त्वं हि श्रियश्रियमुदाहुदारवाचः माया त्वया गुणमयी किल यानि सृष्टा सा ते विभो किमिव नर्मन निर्मिमीते कौतस्कुताः स्थिरकुतर्कवशेन केचित् सत्यां श्रुतौ च बधिरास्त्वयि तन्महिम्ना यस्तावरकृमिपतङ्गमतङ्गजादिषु अन्येषु जन्तुषु सदैव विजायमानः त्वं नित्यनिर्मलनिरञ्जननिर्विकार कल्याणसद्गुणनिधे सैतीरितस्तैः त्वदृष्टिजुष्टमिदमाविरभूदशेषम् नो चेत्कटाक्षयसि नैव भवेत् प्रवृत्तिः
स्थातुं च वांछति जगत्तव दृष्टिपातम् तेन श्रुतौ जगदीशे हि जगत्त्वमेव एवं भगो इह भवत्परतन्त्र एव शब्दोऽपि रूपवदमुष्य चराचरस्य ऐश्वर्यमीदृशमिदं श्रुतिशूदितं ते पापीयसामयमहो त्वयि मोहहेतुः ये त्वत्कटाक्षलवलक्ष्यमिव क्षणं तैः ऐश्वर्यमीदृशमलभ्यमलम्भिपुम्भिः यत्केऽपि सञ्जगरिदे परमेशितृत्वं तेषामपि श्रुतिषु तन्महिमप्रसङ्गात् नित्येषु वस्तुषु भवन्निरपेक्षमेव तत्तत्स्वरूपमिति केचिदिह भ्रमन्तः ऐश्वर्यमत्र तव सावधि सङ्गिरन्ते ब्रूतेऽत्रैतु निरुपाधिगमीशनं ते इच्छात एव तव विश्वपदार्थसत्ता नित्यं प्रयास्तव तु केचन ते हि नित्याः नित्यं त्वदेकपरतन्त्रनिजस्वरूपाः भवत्कमङ्गलगुणा हि निदर्शनं नः विश्वस्य विश्वविदकारणमच्युतत्वं कार्यं तदेतदखिलं चिदचित्स्वरूपम् त्वं निर्विकार इति वेदशिरस्सुघोषो निसीममेव तव दर्शयतीशितृत्वं किं साधनः क्वनिवसन् किमुपाददानः कस्मीफलाय सृजतीश इदं समस्तम् इत्याद्यनिष्ठितकुतर्कमतर्कयन्तः त्वद्वैभवं श्रुतिविदो विदुरप्रतर्क्यम् यत्संवृतं दशगुणोत्तरसप्ततत्त्वैः अण्डं चतुर्दश जगद्भवधातृधाम अण्डानि तत्सु सदृशानि परश्शतानि क्रीडाविधेस्तव परिच्छदतामगच्छन् इच्छाविहारविधये विहितान्यमूनि स्यात्त्वद्विभूतिलवलेशकलायुतांशः या वै न जातु परिणामपदास्पदं सा कालातिगा तव परा महती विभूतिः यद्वैष्णवं हि परमं पदमामनन्तीं खं वाय देव परमं तमसः परस्तात् तेजोमयं परमसत्त्वमयं ध्रुवं यत् आनन्दकन्दमतिसुन्दरमद्भुतं यत् यद्ब्रह्मरुद्रपुरुहूतमुखैर्दुरापम् नित्यं निवृत्तिनिरतैः सनकादिभिर्वा सायुज्यमुज्ज्वलमुशन्ति यदा परोक्ष्यं यस्मात्परं न पदमञ्चितमस्ति किञ्चित् रूपेण सद्गुणगणैः परया समृद्ध्या भावैरुदारमधुरैरपि वा महिम्ना तादृक्तदीदृगिदमित्युपवर्णयन्त्यो वाचो यदीयविभवस्य तिरस्क्रियायै यद्वृद्ध्यपक्षय विनाशमुखैर्विकारैः एतैरसंस्तुतमनस्तमितास्ति शब्दम् यद्गौरवात् श्रुतिषु फल्गुफलं क्रियाणाम् आदिष्टमन्यत सुखोत्तरमध्रुवं च निष्कल्मषैर्निहतजन्मजराविकारैः भूयिष्टभक्तिविभवैरभवैरवाप्यम् अन्यैरधन्यपुरुषैर्मनसाप्यनाप्यं वैकुण्ठनाम तव धाम तदामनन्तीं नित्यातवान्यनिरपेक्षमहामहिम्नोऽपि एतादृशी निरवधिर्नियता विभूतिः ज्ञानोदयो गुणगणाः समतीरसीमाः लक्ष्मीः प्रिया परिजनाः पतकेन्द्रमुख्याः एकस्य एषु हि गुणस्य लवायुतांशः स्यात् कस्यचित् सकलु वां मनसातिगश्रीः ये तादृशोऽत्यवधयः समतीतसङ्ख्याः त्वत्सद्गुणास्त्वमसि तन्निरपेक्षलक्ष्मीः सर्वस्य चैव गुणतो हि विलक्षणत्वम् ऐश्वर्यतश्च किल कश्चिदुदञ्चितः स्यात् तत्प्रत्युतत्वयि विभो विभवो गुणाश्च
संबंधतस्तव भजन्ति हि मंगलत्वं दूरे गुणास्तव तु सत्वरजस्तमांसी तेन त्रयी प्रसयति त्वयि निर्गुणत्वं नित्यं हरे निखिल सद्गुण सागरं हि त्वामामनन्ति परमेश्वरमीश्वराणां ज्ञानात्मनस्तव तदेव गुणं गृणन्ति तेजोमयस्य हि मणेर्गुण एव तेजः तेनैव विश्वमपरोक्षमुदीक्षसे त्वं रक्षात्वदीक्षणत एव यतोऽखिलस्य त्रयुद्यता तव युवत्वमुखैर्गुणौघैः आनन्दमेधितमियानिति सन्नियन्तुं ते शतं त्विति परम्परया प्रवृत्ता नैवैषवां मनसगोचर इत्युदाह एवं तया चतुरया तव यौवनाद्यैः सर्वे गुणास्सह समस्तविभूतिभिश्च प्रव्याहृतास्युरवधीन्नवधीरयन्तो वाचामगोचर महामहिमान एव संवर्तवर्ति निखिलं निरभिज्ञमज्ञं चित्रे च कर्मणि यथार्हमहो नियच्छन् सद्यः कृमिद्रुहिणभेदमभेदमेतत् आविश्चकर्थसकृदीक्षणदीक्षणेन अस्तं यदुद्यदुपचाय्यपचाय चैवम् ईशं दरिद्रमसजङ्गममप्यलिङ्गम् विश्वं विचित्रममिलक्षणवीक्षणेन विक्षोभयस्य नवधिर्बत शक्तिरैषी रूपप्रकारपरिणामकृतव्यवस्थं विश्वं विपर्यसितुमन्यदसच्च कर्तुं क्षाम्यं स्वभावनियमं किमुदीक्षसे त्वं स्वातन्त्र्यमैश्वरमपर्यल्योज्यमाहुः संवर्तसंभृतकरस्य सहस्ररश्मेः उस्रं तमिस्रयदजस्रविहारिहारि नित्यानुकूलमनुकूलनृणां परेषाम् उद्वेजनं च तव तेज उदाहरन्तीं नैव ह्यवाप्यमनवाप्तमिहास्ति यस्य सत्तापि तस्य तव वीक्षणतः प्रजानां सम्पत्तु किं पुनरितो न वदान्यमन्यम् मन्ये त्वमेव खलु मन्दिरमिन्दिरायाः पापैरनादिभवसम्भववासनोत्थैः दुःखेषु यः खलु मीमांसति हन्त जन्तुः तं केवलं नु कृपयैव समुद्धरिष्यन् मे तद्दुष्कृतस्य ननु निष्कृतिमार्थशास्त्रैः शास्त्रैरनादिनिधनैः स्मृतिभिस्त्वदीय दिव्यावतारचरितैः शुभया च दृष्ट्या निःश्रेयसं यदुपकल्पयसि प्रजानां सा त्वत्कृपा जलधि तल्लजवल्गितश्रीः हैहन्तजन्तुषु निरन्तरसन्ततात्मा पाप्माहिनामवदकोऽयमचिन्त्यशक्तिः यस्त्वत्कृपाजलधिमप्यतिवेलखेलम् उल्लङ्घयत्यकृतभासुरभागधेयान् यद्ब्रह्मकल्पनियुतानुभवेऽप्यनाश्यं तत्किल्बिषं सृजति जन्तुरिह क्षणार्धे एवं सदा सकलजन्मसु सापराधम् क्षाम्यस्यहो तदभिसन्धिविराममात्रात् क्षान्तिस्तवेयमियति महती कथं नु मुह्येदहो त्वयि कृताञ्जलिपञ्जरेषु इत्थं स्वतो निखिलजन्तुषु निर्विशेषं वात्सल्यमुत्सुकजनेषु कथं गुणस्ते विश्वं धियैव विरचय्य निचाय्य भूयः सञ्जहृषः सति समाश्रितवत्सलत्वे अजग्मुषस्तव गजोत्तमबृंहितेन पादं पराममृषुषोऽपि चकामनीषां यः कश्चिदेव यदि किञ्चन हन्त जन्तुः भव्यो भजेत भगवन्तमनन्यचेताः तं सोऽयमीदृशय्यानिति वाप्यजानन् हैवैनतेयसममप्युररीकरोषि त्वत्सम्यमेव भजताम् अभिवाञ्छसि त्वम्
तत्सात्कृतैर्विभवरूपगुणैस्त्वदीयैः मुक्तिं ततो हि परमं तव साम्यमाहुः त्वद्दास्यमेव विदुषां परमं मतं तत् तद्वै तथास्तु कतमोऽयमहो स्वभावः यावान्यथाविधगुणो भजते भवन्तं तावान् तथाविधगुणस्तदधीनवृत्तिः संश्लिष्यसि त्वमिह तेन समानधर्मा नीलाञ्जनाद्रिनिभं न समायताक्षम् आजानुचैत्रभुजमायतकर्णपाशम् श्रीवत्सलक्षणमुदारगभीरणाभिं पश्येमदेव शरदः शतमीदृशं त्वाम् अम्भोरुहाक्षमरविन्दनिभाङ्घ्रियुग्मम् आताम्रतामरसरम्यकराग्रकान्तीं भृङ्गालकं भ्रमरविभ्रमकायकान्तीं पीताम्बरं वपुरदस्तु वयं स्तवाम भ्रुविभ्रमेण मृदुशीतविलोकितेन मन्दस्मितेन मधुराक्षरया च वाचा प्रेमप्रकर्षपिशुनेन विकासिना च सम्भावयिष्यसि कदा मुखपङ्कजेन वज्राङ्कुशध्वजसरोरुहशङ्खचक्र मत्सीसुधाकलशकल्पककल्पिताङ्कम् त्वत्पादपद्मयुगलं विगळत्प्रभाभिः भूयोऽभिषेक्ष्यति कदा नु शिरो मदीयम् त्रैविक्रमक्रमदुताक्रमणत्रिलोकम् उत्तमं समुत्तममनुत्तमभक्तिभाजाम् नित्यं धनं मम कदा हि मदुत्तमाङ्गम् अङ्गीकरिष्यति चिरं तव पादपद्मम् उन्निद्रपत्रशतपत्रसगोत्रमन्तः लेखारविन्दमभिनन्दनमिन्द्रियाणां मन्मूर्ध्निहन्तकरपल्लवतल्लजं ते कुर्वन् कदा कृतमनोरथयिष्यसे माम् आङ्गी निसर्गनियता त्वयि हन्तकान्तिः नित्यं तवालमियमेव तथापि चान्यां वैभूषणी भवति कान्तिरलन्तरां सा हैपुष्कलैव निखिलापि भवद्विभूतिः श्रीवत्सकौस्तुभकिरीटललाटिकाभिः केयूरहारकटकोत्तमकण्टिकाभिः उदामदाममणिनूपुरणीविबन्धैः भान्तं भवन्तमनिमेषमुदीक्षिषीय ऐन्दीवरी क्वचिदपि क्वचनारविन्दी चान्द्रातपि क्वचन च क्वचनाथहैनी कान्तिस्तवोढपरभागपरस्परश्रीः पार्येत पारणयितुं किमु चक्षुषोर्मे त्वां सेवितं जलजचक्रगदाशिशार्ङ्गैः तार्क्ष्येण सैन्यपतिनानुचरैस्तथान्यैः देव्या श्रिया सह वसन्तमनन्तभोगे भुञ्जीयसाञ्जलिरसङ्कुचिताक्षिपक्ष्मा कैङ्कर्यनित्यनिरतैर्भवदेकभोगैः नित्यैरनुक्षणनवीनरसार्द्रभावैः नित्याभिवाञ्छितपरस्परणी च भावैः मद्दैवतैः परिजनैस्तव सङ्गसीय यत्किञ्चिदुज्ज्वलमिदं यदुपाख्ययाहुः सौन्दर्यवृद्धिरिति यन्महिमांशलेशः नाम्नैव यां श्रियमुशन्ति यदीयधाम त्वामामनन्ति यतमायतमानसिद्धिः या वै त्वयाप्युदधिमन्थनयत्नलभ्यां यान्तर्हिते च जगदुन्मथनोद्यतोभूः या च प्रतिक्षणमपूर्वरसानुबन्धैः भावैर्भवन्तमभिनन्दयते सदैव रूपश्रिया गुणगणैर्विभवेन धाम्ना भावैर्दारमधुरैश्चतुरैश्चरित्रैः नित्यं तवैव सदृशीं श्रियमीश्वरीं तां त्वां चाञ्चितः परिचरेयमुदीर्णभावः या बिभ्रती स्थिरचरात्मकमेव विश्वं विश्वंभरा परमया क्षमया क्षमा च तां मातरं च पितरं च भवन्तमस्य
व्युच्छन्तु रात्रयैमावरिवस्यतो मीम् भवैरुदारमधुरैर्विविधैर्विलासैः भ्रुविभ्रमस्मितकटाक्षनिरीक्षणैश्च या त्वन्मयी त्वमपि यन्मय एव सा माम् नीलानितान्तमुरलीकुरुतामुदारा भवैरनुक्षणमपूर्वरसानुविद्धैः अत्यद्भुतैरभिनवैरभिनन्द्य देवीः भृत्यान्यथोचितपरिच्छदि नो यथार्हम् सम्भावयन्तमभितो भगवन् भवेयम् हहन्त हन्त हतकोऽस्मि खलोऽस्मि धिङ्माम् मुह्यं नहोऽहमिदं किमु वाच वाचा त्वामन्दमङ्गलगुणास्पदमस्तहेयम् आह स्मर्तुमेव कथमर्हति मादृदं हः अमः प्रसह्य विनिगृह्य विशोध्य बुद्धिम् व्यापूय विश्वमशिवं जरुषानुबद्धम् आधाय सद्गुणगणानपि नाहमर्हः त्वत्पादयोर्यदहमत्र चिरां निमग्नः जानेथ वा किमहमङ्गयदेव सङ्गात् अङ्गीकरोषि न हि मङ्गलमन्यदस्मात् तेन त्वमेन मुररीकुरुषे जनं चेत् नैवामुतो भवति युक्ततमो हि कश्चित् यन्नाभवाम भवदीय कटाक्षलक्षम् संसारगर्त परिवर्तमतो गमाम अगांसि ये खलु सहस्रमजस्रमेव जन्मस्वतन्महि कथं त इमेऽनुकम्प्याः सत्कर्म नैव किल किञ्चन सञ्चिनोमि विद्याप्यवद्यरहिता न च विद्यते मे किञ्चत्पदञ्चितपदाम्बुजभक्तिहीनः पात्रं भवामि भगवन् भवतो दयायाः किं भूयसा प्रलपितेन यदेव किञ्चित् पापाह्वमल्पमुर्वा तदशेषमेषः जानन्न वा शतसहस्रपरार्धकृत्वो योकार्षमेन मगतिं कृपया क्षमस्व देवत्वदीयचरणप्रणयप्रवीण रामानुजार्यविषयीकृतमप्यहो माम् भूयः प्रदर्शयति वैषयिको विमोहो मत्कर्मणः कतरदत्र समानसारम् गर्भेषु निर्भरनिपीडनखिन्नदेहा क्षोदीयसोऽति महतोऽप्यखिलस्य जन्तोः जन्मान्तराण्यन्विचिन्त्य परः सहस्राणि अत्राहमप्रतिविधिर्निहतश्चरामि भूयश्च जन्मसमयेषु सुदुर्वचानि दुःखानि दुःखमतिरिच्य किमप्यजानन् मूढोऽनुभूय पुनरेव तु बालभावात् दुःखोत्तरं निजचरित्रममुत्र सेवे भूयांसि भूय उपयं विविधानि दुःखानि अन्यच्च दुःखमनुभूय सुखभ्रमेण दुःखानुबन्धमपि दुःखविमिश्रमल्पम् क्षुद्रं जुगुप्सितसुखं सुखमित्युपासे लोलद्भिरिन्द्रियः यैरपथेषु नीतः दुष्प्रापदुर्भगमनोरथमध्यमानः विद्याधनाभिजनजन्ममदेन काम क्रोधादिभिश्च हतधीर्न शमं प्रयामि लभ्येषु दुर्लभतरेष्वपि वाञ्छितेषु जाता सहस्रगुणतः प्रतिलम्भनेऽपि विघ्नैर्हतेष्वपि च तेषु समूलघातम् वर्धिष्णुरेव न तु शाम्यति हन्त तृष्णा त्वत्कीर्तनस्तुति नमस्कृतिवेदनेषु श्रद्धा न भक्तिरपि शक्तिरथो न वेच्छाम् नैवानुतापमतिरेष्वकृतेषु किन्नु भूयानहो परिकरः प्रतिकूलपक्षे एतेन वै सुविदितं बतमामकीनं दौरात्म्यमप्रतिविधेयमपारमीशः सम्मूर्च्छतोऽप्यपदमस्ति यतस्त्वदीय निसीमभूमकरुणामृतवीचिवायोः ऐश्वर्यवीर्यकरुणा गरिमक्षमाद्याः स्वामिन्न कारणसुकृत्वमथो विशेषात्
सर्वे गुणास्स विषयास्तव माम अपार घोरागपूर्णमगतिं निहतं समेत्य त्वत्पाद संश्रयण हेतुषु साधिकारान् उद्यञ्चतश्चरित कृत्स्न विधींश्च तांस्तान् त्वं रक्षसीति महिमान तवालमेषः मां चेदनीदृशमनन्य गतिं न रक्षेः या कर्मणामधिकृतिर्यैहोद्यमस्तेषु अप्येष्वनुष्ठितिरशेषमिदं हि पुंसाम् त्वामन्तरेण न कथञ्चन शक्यमाप्तुम् एवं च तेषु मयि चास्ति न ते विशेषः निर्बन्ध एष यदि ते यदशेष वैध संसेविनो वरद रक्षसि नेतरांस्त्वम् तर्हि त्वमेव मयि शक्त्यधिकारवाञ्चाः प्रत्यूह शान्तिमितरच्छ विधेहि विश्वाम् निर्बन्ध एष यदि ते यदशेष वैध संसेविनो वरद रक्षसि नेतरांस्त्वम् तर्हि त्वमेव मयि शक्त्यधिकारवाञ्चाः प्रत्यूह शान्तिमितरच्छ विधेहि विश्वाम् इति श्री वैकुण्ठस्तवः समाप्तः।